पावमाने स्वस्य जनेः सुदुःखा हि पयस्वतीः ऋषिभिः समृतो रसः ब्राह्मणेष्वमृतगोहितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्यजनीः सुदुःखा हि घृतस्युतः ऋषिभिः समृतो रसः ब्राह्मणेष्वमृतगोहितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यं पवित्रम् शतोद्यामगोहिरन्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनादु सोमस्वस्या वरुणः समीच्य यमो राजा प्रभुराभिः पुनादु माम् जातवेदा मूर्जयन्त्या पुनादु तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 प्राज्ञान् दिशदेवार्त्विजो मार्जयन्तान् दक्षिणायान् दिशमासाः पितरो मार्जयन्ताम् प्रतीच्यान् त्रिसुगृहाः पशवो मार्जयन्ताम् उदीच्यान् दिश्यापवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वाजान् दश यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् अदोदरादरैर्नागेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रजजानि हस्मान् स्वावेशो हनमेव यत्वेमहे प्रजदन्नो जुषस्वशन्न एतद्विपदे शञ्चतुष्पदे वास्तोष्पदे शक्मजा सगुंसदाते सक्षेमहिरण्वजा गातुमत्या आवह क्षेम उदयोगे वरन्नो यूयं पाद स्वस्तिभिः सदा नः अमीवः वास्तोष्पदे विश्वारूपाण्या विशन्न सखा सुषेव एधिनः भोजिष्ठामजो भुवस्त्राणभूर्जे दधातनः महेर्णाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः शरीरिव मातरः